षष्ठीदेवी स्तोत्रम् नारायण उवाच स्तोत्रम् शृणु मुनिश्रेष्ठ सर्वकामशुभावहम् वाञ्छाप्रदम् च सर्वेषाम् गूढम् वेदेषु नारद। नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः। शुभायै देवसेनायै षष्ठ्यै देव्यै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः। सुखदायै मोक्षदायै षष्ठ्यै देव्यै नमो नमः। सृष्ट्यै षष्ठांशरूपायै सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः। सारायै शारदायै च परादेव्यै नमो नमः। बालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदायै च कर्मणाम् प्रत्यक्षायै स्वभक्तानां षष्ठ्यै देव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधवर्जितायै षष्ठीदेव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरि मानं देहि जयं देहि द्विषो जहि महेश्वरि धर्मं देहि यशो देहि षष्ठीदेव्यै नमो नमः। देहि भूमिं प्रजां देहि विद्यां देहि सुपूजिते कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः। इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः यशस्विनं च राजेन्द्र षष्ठीदेव्याः प्रसादतः। षष्ठीस्तोत्रमिदं ब्रह्मन् यः शृणोति तु वत्सरम् अपुत्रो लभते पुत्रं परं सुचिरजीविनम् वर्षमेकं च यो भक्त्या सम्पूज्येदं शृणोति च सर्वपापद्विनिर्मुक्तो भावन्ध्या प्रसूयते वीरं पुत्रं च गुणीनं विद्यावन्तं यशस्विनं सुचिरायुष्यवन्तं च सुते देवी प्रसादतः। काकवन्ध्या च या नारी मृतवत्सा च या भवेत् वर्षं श्रुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः। रोगयुक्ते च बाले च पीता माता शृणोति चेत् मासेन मुच्यते बाल षष्ठीदेवी प्रसादतः। इति श्रीदेवी भागवते महापुराणे नवमस्कन्धे श्रीषष्ठीदेवी स्तोत्रं सम्पूर्णम्।